अथ अष्टमोऽध्यायः। मेषराशेः भरणी नक्षत्रस्य प्रथमचरणम्। शिव उवाच भरण्याः प्रथमे पादे नीलकण्ठो भवद्विजः ब्रह्मकर्म परिभ्रष्टः काकुत्स्थनगरे शुभे वैश्येन सह मित्रत्वं क्रयं कृत्वा दिने दिने ब्राह्मणी तत्र वृद्धासीत् पतिपुत्र विवर्जिता तस्या द्रव्यं गृहीतं च विक्रयार्थं द्विजेन तु ततो बहुदिनं यातं तस्या द्रव्यं न दत्तवान्। एवं बहुतिथे काले तस्य मृत्युरजायत ब्रह्मकर्म परिभ्रंशान् नरके पतनं प्रिये। नरकान्निःसृतो देवी सर्पयोनिरजायत सर्पयोनिफलं भुक्त्वा गर्दभत्वमुपागतः पुनः सम्प्राप्तवान् देवी मध्यदेशे च मानुषम् धनधान्यसमायुक्तः पुत्रकन्या विवर्जितः। ततो बहुतिथे काले तदा कन्या भवत्प्रिये स्वर्णपूर्वं हृतं देवी स्वर्णसम्बन्धजा सुता ततः सा वर्धिता कन्या विवाहश्चाभवत् खलु। पितृमातृप्रिया नित्यं युवती तु तदा भवत् तदा सा विधवा जाता माता पित्रोश्च दुःखदा पुनः पुत्रविहीनत्वं प्रायश्चित्तम् अतः शृणु। सूर्यमन्त्रस्य जाप्येन लक्षमेकं वरानने पार्थिवस्यार्चनं सम्यक् त्रयम्बकेति ततो जपेत्। होमं च कारयेत् धीमान् शतब्राह्मणभोजनं पायसं शर्करायुक्तं कारयेत् विधिपूर्वकम्। ततः कूपतडागौ च वाटिका च महापथे एवं कृतेन सन्देहो वंशलाभो वरानने। यदा न क्रियते देवी तदा वंशो न जायते इति अष्टमोऽध्यायः।